भूतं यच्च भव्यम् उतामृतत्वस्यैशानः यदन्नेनातिरोहते एतावानस्य महिमा अतोऽध्यायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवे त्रिपादोद्वौदैः पुरुषः पादोऽस्येहाववात् पुनः ततो विश्वज्ञक्रामत सासनानसने अभि तस्माद् जायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चात् भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञवतन्वता वसन्तो अस्यासीदाद्यं ग्रीष्म इद्मः शरद्दविः सप्तास्यासन्न स्परिदयः त्रिसप्तसमिधः कृताः ते वा यज्ञं तन्वानाः अभग्नं पुरुषं वसुं तं यज्ञं बर्हिषि प्रोक्षण्णो पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये तस्माज्जज्ञात् सर्वभूतः संवृतं वृषदाद्यं वसोगुस्तागुश्चक्रे वायव्यानो आरण्यान् ग्राम्याश्च ये तस्माज्जज्ञात् सर्वभूतः ऋजः सामानि जिग्निरे चन्दागुंसि जिग्निरे तस्माज्जाता अजावयः यत्पुरुषं यददुः कतिधा व्यकल्पयन् मुखङ्गिमस्य कौ बाहु कावूरोपादावुच्यते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरोदद्य यद्वैस्यः पभ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौ समवर्तत अभ्यां भूमिद्दिशस्रोत्रात् तथा लोकागम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवन्नं तमसस्तु पारे सर्वाणि रूपाणि विचित्रधीरः नामानि कृत्वा विवदन् यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रतिचस्त्रचस्त्रः तमेवं विद्वान्नमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनाकं महिमानश्च जन्ते यत्र पूर्वे साध्याः सन्ति देवाः अध्यः सम्भूतः पृथिव्यैरसाश्च विश्वकर्मणः समवर्तताधि तस्य द्रष्टा विविधद्रूपमेति तत्पुरुषस्य विश्वमाजा